नमांसि। अद्यावधि वयं प्रचारतः दूरे आस्म, तत्र कारणानि अपि आसन्। तेन प्रसिद्धपराङ्मुखत्वेन लाभाः अपि अभूवन्। परम् इदानीं समयः आगतः अस्ति पुनश्चिन्तनाय। स्वयम् अस्माकं गुणसंस्कारान् अनाशयित्वा कस्मिन् अपि स्वप्रचारेच्छा यथा न उत्पद्येत्, तथा जागरूकतां वहन्तः कार्यकर्तॄणां प्रसिद्धिप्रियतां विना संस्कृतस्य विषये प्रचारः यथा अधिकाधिकं भवेत्, प्रतिनगरं प्रतिस्थानं संस्कृतसम्बद्धाः वार्ताः प्रतिदिनं यथा स्युः तथा कर्तुम् अवश्यमेव प्रयत्नः कर्तव्यः। मित्राणि, वयं प्रसारमाध्यमानां महत्त्वम् अवगच्छेम। जयतु संस्कृतं, जयतु भारतम्।